प्रातस्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाट्यं मन्दस्मितं मृगमदोज्ज्वलपालदेशम् प्रादर्भजामि ललिताभुजकल्पवल्लीं रत्नाङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गतशोभमानां पुण्ड्रेषु चापकुसुमेषु शृणीर्ददानां प्रादर्नमामि ललिताचरणारविन्दं भक्तेशदाननिरतं भवसिन्धुपोतं पद्मासनातिसुरनायकपूजनीयं पद्माङ्कुशध्वजसुदर्शनलाञ्छनाट्यम् प्रातस्तुभे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूरां प्रादर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगदां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमितं ललिताम्बिकाया सौभाग्यतं सुललितं पठति प्रभाते तस्मै ददाति झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्दकीर्तिम्।